नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। संसद भवनस्य जीएमसी बालयोगी प्रेक्षागृहे यः मंगलमिलन इत्याख्यः एनडीए संसदीय दलस्य उपवेशनम् आयोजितम्। अस्मिन् उपवेशने गठबन्धन सहयोगिभिः भारतस्य सुदीर्घकालं यावत् सेवारत निर्वाचित प्रधानमन्त्रित्वस्य पदालङ्करणाय प्रधानमन्त्रिणः नरेन्द्र मोदिनः अभिनन्दन प्रस्तावः पारितः। वार्ताहरैः सह सम्भाषमाणः संसदीय कार्यमन्त्री किरेन रिजिजूः प्रत्यपादयत् यत् उपवेशनावधौ प्रधानमन्त्रिणा मोदिना भविष्ये देशे सर्वासां परीक्षाणां प्रश्नपत्र प्रकटनरोधनाय सर्वैः हितधारकैः सह समन्वित प्रयासानां समाहवानं व्यदायि। सः प्रावोचत् यत् प्रश्नपत्र गौप्यता भंग प्रकरणेषु लिप्तानां जनानाम् उपरि दृढकार्याचरणं सहैव देशस्य यूनां हितरक्षणाय सर्वकारस्य प्रतिबद्धता प्रधानमन्त्रिणा पुनरावर्तिता। संसद भवनस्य प्रावृट् सत्रस्य कार्याचरणं ह्यः नीट् प्रश्नपत्रिका गौप्यता भंग प्रकरणे विपक्षी सदस्यानां निरन्तर कोलाहलेन आगामी दिनं यावत् स्थगितम्। विपक्षस्य अवरोधत्वात् उभयोः सदनयोः कार्याचरणं तावत् वारत्रयम् अपवारितम्। प्रातः 11 वादने यदा लोकसभायाः क्रियाकलापाः आरब्धाः तदा अध्यक्षेण ओम बिर्ला वर्येण प्रश्नकालस्य सञ्चालनाय बहुधा प्रयासाः विहिताः, किन्तु विपक्षी सदस्याः नीट् प्रश्नपत्रिका गौप्यता भंग प्रकरणमादाय विरोधं प्रादर्शयन्। अध्यक्षः सदनस्य सञ्चालनाय समेभ्यः सहयोगम् अयाचत्, परञ्च अविरत प्रतिरोध कारणात् लोकसभा मध्याह्नं 12 वादनं यावत् स्थगिता कृता। सिक्किम राज्यस्य नामची मण्डलस्य समरुड् क्षेत्रे NHPC तीस्ताचरण 6 जलविद्युत् परियोजनायाः निर्माणाधीने सुरंगे अवरुद्धान् जनान् सुरक्षिततया निष्कासयितुं तीव्र उद्धारकार्यम् अहोरात्रं प्राचलत्। उद्धारदलेन सम्प्रति 11 मृतात्मनां देहाः समुद्धृताः सन्ति। आशंक्यते यत् परह्यः भूस्खलन कारणात् ध्वस्ते सुरंगे न्यूनतमं 25 श्रमिकाः ह्यः अवरुद्धाः आसन्। प्रधानमन्त्री नरेन्द्र मोदी सिक्किम राज्यस्य मुख्यमन्त्रिणा प्रेम सिंह तमांग गोले इत्यनेन सह दूरभाषायाः वार्तां विधाय सर्वाः सहायताः प्रदातुं प्रतिबद्धतां प्रकटितवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मू ह्यः अवोचत् यत् भारत उत्तर मेसिडोनिया देशौ लोकतान्त्रिक मूल्यानां परस्पर आधारस्य आधारेण च स्वकीय प्रगाढ मैत्री सम्बन्धं पुनः सुदृढम् अकुरुताम्। स्कोप्ये नगरे उत्तर मेसिडोनिया देशस्य राष्ट्रपतिना गोर्डाना सिलियानोव्स्का दाउकोवा इत्यनया सह द्विपक्षीय वार्तानन्तरं वार्ताहरैः सह भाषमाणा राष्ट्रपतिः मुर्मू प्रत्यपादयत् यत् उभौ पक्षौ द्विपक्षीय सहयोगस्य समग्र व्याप्तिं समालोकितवन्तौ, सहैव क्षेत्रीय वैश्विक विषयेषु विचार विनिमयं कृतवन्तौ। सा प्रज्ञापितवती यत् भारत उत्तर मेसिडोनिया व्यापारिक मञ्चः आर्थिक सम्बन्धान् दृढीकर्तुं बहुमूल्यं मञ्चं प्रदास्यति। अनेन सह राष्ट्रपतिः मुर्मू भारत पक्षतः मेसिडोनिया देशाय आईटेक प्रशिक्षण स्थानानां संख्यां द्विगुणीकर्तुम् उद्घोषयत्। यस्मिन् कृत्रिम बुद्धिमत्ता सम्बन्धाः पाठ्यक्रमाः अपि समाविष्टाः सन्ति। सांस्कृतिक सम्बन्धस्य विषये च राष्ट्रपतिः अवोचत् यत् उभावपि देशौ पारस्परिक चिकित्सा पद्धतिं सविशेषं केन्द्रीकृत्य स्वास्थ्य सहयोग सहमति पत्रस्य नवीकरणं करिष्यतः। सा स्कोप्ये संग्रहालये महात्मा गान्धिनः प्रतिमायाः संयुक्त अनावरण विषये सन्तोषं प्राकटयत्। राष्ट्रपति मुर्मू विश्वासं प्राकटयत् यत् तस्याः एषा
युगान्तरकारिणी यात्रा द्वयोः राष्ट्रयोः बहु आयामी सहभागितां पुनरपि सुदृढां करिष्यति, द्विपक्षीय सम्बन्धान् च नूतन शिखरं प्रति नेष्यति। अस्य मासस्य 19 दिनाङ्के MV गोल्डन लियो इति वाणिज्यिक पोते दुरापन्नस्य घातक आक्रमणस्य पृष्ठभूमौ भारतेन ह्यः रूस देशस्य कूटनीतिक अधिकारी व्लादिमीर लादानोव इत्यसौ वैदेशिक कार्य मन्त्रालयम् आहूतः। अस्मिन् दुःखादाक्रमणे 4 भारतीय नागरिकाः स्वप्राणान् अत्यजन्। उत्तराखंड राज्ये अश्रान्तं जलावृष्टे तथा यात्रा मार्गेषु संभाव्य भूस्खलन संकटस्य कारणात् अवधानतया परह्यः स्थगिता सुप्रसिद्धा चारधाम यात्रा ह्यः पुनः समारब्धा। इयं पावनी यात्रा मंडल प्रशासन आरक्षिबलेन अथ अन्य अधिकारिवर्गैः सह समन्वयं विधाय सुचारुरूपेण सञ्चाल्यते। अधुना तावत् तीर्थमार्गेषु अहर्निशं सूक्ष्म प्रत्यवेक्षणं प्रचलति। आपत्क्षेत्रेषु च सर्वोच्च सतर्कता वर्त्यते इति वार्ताः। धन्यवादाः।